स्वप्न में गया। हाँ हो गया, शुरू हो गया। चलिए आप लोग वहीं से जान रहे हैं। ठीक है, ठीक है, तो इसको बंद करता हूँ। तो चलिए, एक हुआ था कहाँ। हाँ वस्तुध्वनयः पद्यस्यास्य कियन्तः सन्तीति व्याख्यायमानः विषयः वर्तते। अथवा त्रिजगत्कण्टको हिरण्यकश्यपो विश्वस्य उत्क्लेशकरः अत्रतः प्रारम्भः। हाँ एवं एवं। तर्हि हाँ उक्तं यत् आरती ही यह वर्तते, स आरती ही छेद्या कथं भवति, तो आरतेः छेद्यत्वं कथं वर्तते इति प्रश्नः आसीत्। तस्य उत्तरं दत्तं यत् आरतीः यद्यपि अमूर्ता अस्ति, तथापि नखाः ये सन्ति ते स्वेच्छया निर्मिताः वर्तन्ते। अतः स्वेच्छया निर्मितैः नखैः अमूर्तायाः अपि आरतेः छेद्यत्वं न विरुद्धं वर्तते। ये नाखून सामान्य नाखून नहीं है, स्वेच्छा से निर्मित हैं। इसलिए स्वेच्छा से निर्मित जो नख हैं वो आरती का भी छेदन कर सकते हैं। माने अमूर्त जो आरती है उसको भी छिन्न कर सकते हैं, काट सकते हैं। हम लोगों के जो नख हैं वे स्वेच्छा निर्मित नहीं हैं, पूर्व जन्म में किए गए कर्म के अनुसार ये निर्मित हैं, स्वेच्छा निर्मित नहीं है। इसलिए इनमें आरती की छेदकता नहीं है। यही यहाँ तक हुआ था। तो तदीयानाम नखानाम स्वेच्छा निर्माणो चित्यात् संभाव्यते एव इति, ऐसा ये कहा। अथवा इसकी दूसरी व्याख्या करते हैं कि आरती शब्द का यहाँ लक्ष्य अर्थ हिरण्यकशिपु ही है, क्योंकि आरती का वो जनक है, आरती का कारण है हिरण्यकशिपु। अतः उसी को आरती कह दिया गया। जैसे घी को ही हम आयुः कह देते हैं, घी का नाम नहीं लेते हैं, आयुः पिबामी। तो आयुः शब्द तत्र लक्षणया घृत परः। तो यहाँ यही कहते हैं अथवा त्रिजगत कंटकः, त्रयाणाम जगताम यह वर्तते कंटकः, कंटकवत पीडकः। कंटक शब्दस्य अर्थः शत्रुः अपि वर्तते। तो त्रयाणाम जगताम यह कंटकः वर्तते कः, तो हिरण्यकशिपुः यह अस्ति। स हिरण्यकशिपुः विश्वस्य सर्वस्य उत्क्लेशकरः, उत्क्लेशस्य उत्कृष्टस्य क्लेशस्य कष्टस्य, करः मने कारकः जनकः वर्तते। करोति इति करः, उत्क्लेशस्य करः उत्क्लेशकरः, षष्ठी तत्पुरुषः यत्र समासः। उत्क्लेशं करोति इति उत्क्लेशकरः इति विग्रहः व्याकरण दृशा उचितः नास्ति। तथा सति
कर्मणि अन इति सूत्रेण अण प्रत्ययः स्यात् तदा यथा कुंभकारः इति भवति तथा उत्क्लेशकारः इति शब्दः स्यात् न तु उत्क्लेशकरः। अतः करोति इति करः उत्क्लेशस्य करः उत्क्लेशकरः। तो क्री धातोः अत्र पचादित्वं स्वीकृत्य अच प्रत्ययः कर्तरि स्वीकरणीयः यथा नंदीग्रही पचादिभ्यो लीन्युन् यचः। तो पचति इति पचः तथैव करोति इति करः इति स्वीकरणीयम्। तो त्रिजगत कंटकः हिरण्यकशिपुः यः वर्तते स उत्क्लेशस्य करः अस्ति इति हेतौ वर्तते। इति तस्मात् कारणात् स एव त्रिजगत कंटकः विश्वस्य उत्क्लेशकरः हिरण्यकशिपुः एव वस्तुतः मूर्ता एव आरतिः वर्तते। मूर्तः आरतिः वर्तते। मूर्तिमान् मूर्तिमती आरतिः अस्ति। तो मूर्ता एव आरतिः वर्तते। तर्हि किम् आरती शब्दस्य मुख्यार्थः वर्तते स हिरण्यकशिपुः तदा वदति न लक्ष्यार्थः अस्ति। कथम? तो प्रपन्नानां भगवदेक शरणानां जनानां आरतीकारित्वात् आरतीकारी अस्ति। आरतीं कर्तुं शीलं यस्य जातं स्वभावः यस्य जातः कि पीडां जनयिष्यति एव। त आरतीं करोति इति आरतीं कर्तुं शीलं यस्य स आरतीकारी। पीडनम् एव यस्य स्वभावः वर्तते। तर्हि सुप्य जातो निनिस्ताच्छिल्ये निनिः इति निनि प्रत्ययः आरतीकारी अस्ति। तस्य भावः आरतीकारिणः भावः आरतीकारित्वम्। इदम् आरतीकारित्वात् इदम् आरतीकारित्वं वर्तते हिरण्यकशिपौ। तो आरती जनकत्वं वर्तते हिरण्यकशिपौ। यथा घृते आयुषः जनकत्वं वर्तते आयुष्कारित्वं वर्तते। तो आरतीकारित्वात् एव आरती शब्देन स उक्तः। हाँ, लक्षणया तत्रापि अत्र साध्यवसानया शुद्धा लक्षणया आरती शब्दस्य मुख्यार्थः पीडा वर्तते। लक्ष्यार्थः वर्तते अत्र हिरण्यकशिपुः। तद्वयोः मध्ये कार्यकारणभावः सम्बन्धः वर्तते। कारणम् अस्ति हिरण्यकशिपुः। कार्यं वर्तते कार्यभूता अस्ति आरती पीडा। तो आरतीकारित्वात् केषाम् आरतीकारित्वात् तज्जनानां प्राणिनां। केषां प्राणिनां तप्रपन्नानां ये प्रपत्तिं स्वीकृतवन्तः। प्रपत्तिः इति उच्यते शरणागतिः। सरेंडर इति उच्यते कि भवान् एव मम सर्वस्य जीवनस्य रक्षकः विनाशकः अथवा यत्किंचित् भवतु भवान् एव मद्विषये चिन्तयतु। एतादृशः यः संकल्पः वर्तते भक्तस्य भगवन्तं प्रति कि भवान् एव तत्करोतु यत् रोचते मम विषये। अहं तु अल्पबुद्धिः अस्मि। किमपि याचनां यदि करोमि
तदा याचनायाः विषयः असौ अर्थः अतीव क्षुद्रः भवितुम् अर्हति। यथा बालकः पितरं प्रति क्षुद्रं वस्तु याचते कि मह्यम एतदेव देयं, बैलून तो बलून देयम् एव। तर्हि ये भक्ताः भगवन्तं प्रति आत्मानं आत्मीयं समग्रं जीवनं समर्पितवन्तः ते अत्र प्रपन्नाः उच्यन्ते। तत्र भगवतः रामस्य वचनं वर्तते, तेन उक्तं कि सकृदेव प्रपन्नाय तवास्मि इति याचते, अभयं सर्वभूतेभ्यः ददाम्येतत् व्रतं मम। यः कश्चिदपि मां याचते कि अहं तव अस्मि, तो सकृत एव यदि प्रपत्तिं स्वीकरोति। पुनः पुनः कथनस्य आवश्यकता नास्ति, यतो हि बुद्धिः प्रतिक्षणं वर्धमाना विपरिणममाना भवति। अतः सकृदपि कदाचित् कृतं तदा स प्रपन्नः जातः। प्रपन्नानाम् अतएव भगवदेक शरणानाम्। भगवान एक शब्दः अत्र एवार्थः केवलार्थः बोध्यः, एके मुख्यान्य केवलाः। तो भगवान एव एकः, भगवान एव वर्तते शरणं रक्षकम् आश्रयश्च येषां तेषां भगवदेक शरणानाम्। शरण शब्दस्य अर्थः रक्षकः अपि भवति, आश्रयः गृहम् अपि भवति। तो भगवान एव येषां रक्षकः वर्तते, येषां च गृहवत् आश्रयः वर्तते, तेषां भगवदेक शरणानां जनानां आर्तिकारित्वात् पीडाजनकत्वात् मूर्ता एव आर्तिः वर्तते हिरण्यकशिपुः। तम ये छिन्दन्ति ये विनाशयन्ति, तो तम हिरण्यकशिपुं विनाशयद्भिः आर्तिः एव उच्छिन्ना भवति। कारणं यदि उच्छिन्नं तर्हि कार्यम् अपि उच्छिन्नम् एव भवति। तो यदि हिरण्यकशिपुः एव नृसिंहेन उच्छिन्नः विनाशितः, तर्हि हिरण्यकशिपोः जायमाना या आर्तिः वर्तते, सा आर्तिः अपि उच्छिन्ना भवति। तो आर्तिः एव उच्छिन्ना भवति इति परमेश्वरस्य भगवतः परमशब्दः दत्तः, येन ततः कश्चन ईश्वरः अधिकः नास्ति। परमश्चासो ईश्वरः तस्य परमेश्वरस्य तस्यामपि अवस्थायाम् अर्थात